देवराज इंद्र कृत श्री महालक्ष्मी पूजनम् सम्पूज्य ब्रह्मवाक्येन चोपचाराणि षोडश ददौ भक्त्या विधानेन प्रत्येकं मन्त्रपूर्वकं प्रशस्तानि प्रकृष्टानि वराणि विविधानि च अमूल्यरत्नसारं च निर्मितं विश्वकर्मणा आसनं च विचित्रं च महालक्ष्मी प्रगृह्यतां शुद्धं गङ्गोदकमिदं सर्ववन्दितमीप्सितं पापेघ्नं वह्निरूपं च गृह्यतां कमलालये पुष्पचन्दनदुर्वादि संयुतं जाह्नवीजलम् शङ्खगर्भस्थितं स्वर्ग्यं गृह्यतां पद्मवासिनि सुगन्धि पुष्पतैलं च सुगन्धामकलिफलम् देहसौन्दर्यबीजं च गृह्यतां श्रीहरेः प्रिये कार्पासजं च क्रोमीजं वसनं देवि गृह्यतां रत्नस्वर्णविकारं च देहभूषा विवर्धनं शोभायै श्रीकरं रत्नं भूषणं देवि गृह्यतां सर्वसौन्दर्यबीजं च सद्यः शोभाकरं परं वृक्षनिर्यासरूपं च गन्धद्रव्यादिसंयुतं श्रीकृष्णकान्ते धूपं च पवित्रं प्रतिगृह्यतां सुगन्धियुक्तं सुखदं चन्दनं देवि गृह्यतां जगच्चक्षुस्वरूपं च पवित्रं तिमिरापहं प्रदीपं सुखरूपं च गृह्यतां च सुरेश्वरी नानोपहाररूपं च नानारससमन्वितम् अतिस्वादुकरं चैव नैवेद्यं प्रतिगृह्यताम् अन्नं ब्रह्मस्वरूपं च प्राणरक्षणकारणं तुष्टिदं पुष्टिदं चैव देव्यन्नं प्रतिगृह्यताम् शाल्यन्नजं सुपक्वं च शर्करागव्यसंयुतं स्वादुयुक्तं महालक्ष्मी परमान्नं प्रगृह्यतां शर्करागव्यपक्वं च सुस्वादु सुमनोहरं नानाविधानि रम्याणि पक्वान्नानि फलानि च सुरभिस्तनसन्त्यक्तं सुस्वादु सुमनोहरं मर्त्यामृतं सुगव्यं च गृह्यतामच्युतप्रिये सुस्वादुरससंयुक्तं इक्षुवृक्षसमुद्भवम् अग्निपक्वम् अतिस्वादु गुडं च प्रतिगृह्यतां यवगोधूमसस्यानां चूर्णरेणुसमुद्भवं सुपक्वं गुडव्याक्तं मिष्टान्नं देवि गृह्यतां सस्यचूर्णोद्भवं पक्वं स्वस्तिकादिसमन्वितं मया निवेदितं भक्त्या नैवेद्यं प्रतिगृह्यतां शीतवायुप्रदं चैव दाहे च सुखदं परं कमले गृह्यतां चेदं व्यञ्जनं श्वेतचामरं ताम्बूलं च वरं रम्यं कर्पूरादिसुवासितम् जिह्वाजाड्यश्छेदकरं ताम्बूलं प्रतिगृह्यतां सुवासितं सुशीतं च पीपासानाशकारकं जगज्जीवनरूपं च जीवनं देवि गृह्यतां देवसौन्दर्यबीजं च सदा शोभाविवर्धनं कार्पासजं च कृमीजं वसनं देवि गृह्यतां रक्तस्वर्णविकारं च देहभूषा विवर्धनम् शोभाधारं श्रीकरं च भूषणं देवि गृह्यतां नानाऋतुषु निर्माणं बहुशोभाश्रयं परं शूरभूपप्रियं शुद्धं माल्यं देवी प्रगृह्यतां शुद्धिदं शुद्धरूपं च सर्वमङ्गलमङ्गलं गन्धवस्तुद्भवं रम्यं गन्धं देवी प्रगृह्यताम् पुण्यतीर्थोदकं चैव विशुद्धं शुद्धिदं सदा गृह्यतां कृष्णकान्ते त्वं
रम्यम् आचमनीयकं रत्नसारादिनिर्माणं पुष्पचन्दनचर्चितं वस्त्रभूषणभूषाढ्यं सुतल्पं देवि गृह्यतां यद्यद्द्रव्यम् अपूर्वं च पृथिव्याम् अपि दुर्लभं देवभूषार्हभोग्यं च तद्द्रव्यं देवि गृह्यतां द्रव्याण्येतानि दत्त्वा च भूतेन देवपुङ्गवः मूलं जजापभक्त्या च दशलक्षं विधानतः जपेन दशलक्ष्येण मन्त्रसिद्धिर्बभूवः मन्त्रश्च ब्रह्मणा दत्तः कल्पवृक्षश्च सर्वतः लक्ष्मी माया कामवाणी हिंका कमलवासिनी वैदिको मन्त्रराजोऽयं प्रसिद्धः स्वाहयान्वितः कुबेरोऽनेन मन्त्रेण परमैश्वर्यमाप्तवान् राजराजेश्वरो दक्षः सावर्णिर्मनुरेव च मङ्गलोऽनेन मन्त्रेण सप्तद्वीपे वनीपतिः प्रियव्रतोत्तानपादौ केदारो नृप एव च एते सिद्धाश्च राजेन्द्र मन्त्रेणानेन नारद सिद्धे मन्त्रे महालक्ष्मी शक्राय दर्शनं ददौ रत्नेन्द्रसारनिर्माण विमानस्थावरप्रदा सप्तद्वीपवतीं पृथ्वीं छादयन्ती त्विषाचसा श्वेतचम्पकवर्णाभा रत्नभूषणभूषिता ईषदास्य प्रसन्नास्य भक्तानुग्रहकातरा बिभ्रती रत्नमालां च कोटिचन्द्रसमप्रभां दृष्ट्वा जगत्प्रसूं शान्तां तुष्टावैतां पुरन्दरः पुलङ्काचितसर्वाङ्गः साश्रुनेत्रः कृताञ्जलिः इति श्रीदेवराज इन्द्रकृत श्रीमहालक्ष्मीदेवीपूजनं श्रीमहालक्ष्मीर्पणमस्तु। श्री महालक्ष्मी का पूजन करने के पश्चात देवराज इंद्र ने ओम श्रीं ह्रीं क्लीं ऐं कमलवासिन्यै स्वाहा इस मंत्र का 10 लाख बार जप करके श्री महालक्ष्मी जी को प्रसन्न करके लिया।